स्तधावारो नक्षत्रं विष्णुरेव च योगश्च करणं जैव सर्वविष्णुमयं जगत्। ओं विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीये परार्धे अमरेली जनपदान्तर्गत तथास्तु विद्यापीठस्य परमपवित्रे प्राङ्गणे भगवतोः राधाकृष्णयोः चरणसान्निध्ये अद्य मासानाम् उत्तमे मासे चैत्रमासे शुक्ले पक्षे एकादश्यां तिथौ अद्य वारश्रेष्ठः मङ्गलवासरे आश्लेषा नक्षत्रे शूलयोगे वणिजकरणे मीनराशि सिंहराशिस्थिते परं कर्कराशिस्थिते चन्द्रे मीनराशिस्थिते सूर्ये शेषेषु ग्रहेषु यथा यथं राशिस्थानस्थितेषु षत्सु यजमानगोत्रोच्चारः शिवाय पडेल् इत्याख्यः वेदशाखासूत्रप्रवररहितः यजमानः तस्य प्रतिनिधिभूतः धवलकुमारशर्मा अयं ब्राह्मणः। मम यजमानस्य सकलमनोकामना संसिद्ध्यर्थं तस्य जीवने निरन्तरसुखसमृद्धिप्राप्त्यर्थं भगवतः राधाकृष्णयोः परम आशीर्वादप्राप्त्यर्थम् अद्य ब्राह्मणद्वारा भागवतयागाख्यं कर्म अहं करिष्ये। तन्मे मनः शिवसङ्कल्पमस्तु।